ध्यानः। अधुना वयं सर्वे वर्णमाला पठामः। प्रथमं भेदः पश्यामः। भाषा, वाक्यानि, पदानि, वर्णाः। वर्णः अर्थम् अक्षरं। वर्णानां समूहः वर्णमाला। भेदाः वर्णानां भेदाः स्वराः, व्यञ्जनानि। स्वराः अर्थं स्वयं राजन्ते इति स्वराः। व्यञ्जन्ते एभिरिति व्यञ्जनानि। स्वराः अ, आ, इ, ई, उ, ऊ, ऋ, ॠ, लृ, ए, ऐ, ओ, औ। त्रयोदश स्वराः सन्ति। स्वरायाः भेद पश्यामः। ह्रस्वस्वराः, दीर्घस्वराः, प्लुतस्वराः। ह्रस्वस्वराः अर्थं पश्यन्तु। एकमात्राकालिकः स्वरः ह्रस्वस्वराः। My dear students, which take less time to pronounce. अल्पमात्र ह्रस्वस्वराः। ह्रस्वस्वराणाम् उच्चारणार्थम् एकमात्राकालः। एकमात्रा अर्थं लेस् टैम्। ओके, एकमात्रा। पश्यन्तु, अहम् अधुना एकमात्रा स्वरामः अत्र अधुना वयं पश्यामः। अ, इ, उ, ऋ, लृ। एकमात्रकालः। अधुना दीर्घस्वराः अर्थं द्विमात्रकालः अत्र आवश्यकः अस्ति। द्विमात्रकालिकः स्वरः दीर्घस्वरः भवति। दीर्घस्वराणाम् उच्चारणार्थं द्विमात्रकालः आवश्यकः। अत्र पश्यन्तु। आ, इ, उ, ऋ, ए, ऐ, ओ, औ। दीर्घस्वराः। अधुना वयं सर्वे प्लुतस्वराः पश्यामः। त्रिमात्रकालिकः प्लुतस्वराः। त्रिमात्रकालिकः, which take little bit longer time to pronounce. प्लुतस्वराणाम् उच्चारणार्थं त्रिमात्रकालः आवश्यकः। प्लुतस्वराणाम् उच्चारणार्थं त्रिमात्रकालकः आवश्यकः। अत्र पश्यन्तु। अ, ई, उ, ऋ, लृ, ए, ऐ, ओ, औ। प्लुतस्वराः। अत्र पश्यन्तु सर्वे। ह्रस्वस्वराः, हरितवर्णः। दीर्घस्वराः पश्यन्तु। तदनन्तरं प्लुतस्वराः। प्लुतस्वरः रक्तवर्णः मध्ये अस्ति। नीलवर्णमध्ये दीर्घाः स्वराः सन्ति। भवन्तः सर्वे लिखन्तु। अधुना वयं सर्वे व्यञ्जनानि पश्यामः। अत्र पश्यन्तु, व्यञ्जनानि। व्यञ्जनानि तत्र भेदाः सन्ति। पश्यन्तु, भेदाः किं सन्ति इति। स्पर्शव्यञ्जनानि
sparsha, touch, sparsha vyanjanani. By making the touch of the tongue, you pronounce the letter that all are called as sparsha vyanjanani. Each letter doesn't include a vowel in this. This consonant is completed when you will add vowel in this. Then that consonant will become Purna, full letter. Okay, students, Purna Akshara. Now, this letter is half letter because it doesn't have vowel in it. These letters are 25, which are called as, which are already touched, means you are, when you pronounce these words, there is a, you touch to sometimes to the teeth, sometimes to the lips. So according to the system of your mouth, it is divided into 5 groups. One is K group, one is Ch group, one is T group, one is T group, and one is P group. अत्र पश्यन्तु, यत्र यत्र व्यञ्जनानाम् अत्र समूहः भवति, यत्र यत्र स्पर्श भवति, तत्र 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 सर्वाणाम् एकैकं समूहं कृतवन्तः. अत्र पश्यन्तु, क, ख, ग, घ, ङ, क, ख, ग, घ, ङ, च, छ, ज, झ, य, ट, ठ, ड, ढ, न, त, थ, द, ध, न, प, फ, ब, भ, म. विस्ताररूपेण अनन्तरं पश्यामः. परन्तु अत्र अधुना 25 25 consonants are there, which are known as sparsha vyanjanani. Then antha, antastha vyanjanani. Antastha vyanjanani, which comes from your inner, you can tell it at the inner vocal side, you can tell it as, suppose y, r, l, v. We will read it in detail later. Ushma vyanjanani. When you pronounce these letters sh, sh, s, h, ushma means heat. When you pronounce these letters, the heat of your body comes out through the mouth. So these letters are called as ushma vyanjanani. Sh, sh, s, h. Anuswarah am, visargah ah. Now let us understand in detail all these contains what we have just now understood. Swaraha trayodash means 13. Vyanjanani, consonants are divided into number 1, sparsha vyanjanani, panchavimshatihi means 25. Antasthaha 4, ushmanaha 4, ayogavahaha 2, ahatya 48. अत्र वयं सर्वे पश्यामः. आहत्य किम् अस्ति इति अनन्तरं पश्यामः. अत्र पश्यन्तु, माहेश्वरी सूत्राणि. माहेश्वरी सूत्राणि अर्थं किम् अस्ति? महा ईश्वर सूत्राणि, माहेश्वर सूत्राणि. My dear students, these are the letters which are known as Shankara Sutras or Shankara Sutras. It is a story that when the Shankar started dancing, that time through the vibrations these all letters have come out.
So they are known as Maheshwara Sutrani. डमरूनादं कृत्वा यदा शङ्करः डमरूनादः कृतवान् तदा अक्षराणि आगतवन्तः. ते अक्षराणि माहेश्वरीसूत्राणि इति कथितवती. अतः अधुना वयं सर्वे माहेश्वरीसूत्राणि किम् अस्ति इति पठामः. अ इ उण् एक, रुल् ऋक् द्वे, ए औङ् त्रि, त्रय, ऐ औच् चतुर्थ, हयवरट् पञ्चम, लण् षट्, ञमङणनम सप्त, जभय अष्ट, गढदश नव, जबगडदश जबगडदश दश, खफ छठ थ चट तव एकादश, कपय द्वादश, शशसर त्रयोदश, हल् चतुर्दश. चतुर्दश माहेश्वरीसूत्राणि सन्ति. अधुना अस्य PDF अहं प्रेषयामि. भवन्तः सर्वे छात्राः लिखन्तु. द्वितीयभागे वयं सर्वे उच्चारणस्थानं पश्यामः. वर्णस्य उच्चारणस्थानं पश्यामः. धन्यवादः.